నమస్తే. ఇన్నాళ్ళు నన్ను సపోర్ట్ చేస్తూ, ఎంకరేజ్ చేస్తూ మీ ప్రేమని నాకు అందిస్తున్న ప్రతి ఒక్కరికి కృతజ్ఞతలు. అలాగే ఈ వీడియో కూడా ఖచ్చితంగా మీకు ఉపయోగపడుతుంది. లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసి మీ సపోర్ట్‌ని నాకు అందించండి. అలాగే ఈ వీడియో పట్ల మీకున్న అభిప్రాయాన్ని కామెంట్ సెక్షన్‌లో కామెంట్ చేసి తెలియజేయండి. ఇప్పుడు వీడియోని చూద్దాం. सोमवृष्ट्यं भवावाजस्य संगते ओम दधिक्रावण्णो अकारिषं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणआयोगुं सितारिषत ओम घृतं मिमिक्षरे घृतमस्य योनिर्घृते श्रुतो घृतमवस्य धाम अनुश्वधमावह मातजस्वस्वाहा कृतं वृषभवक्ष्य हव्यम् ओम भुवाता ऋतायते मधुक्षरन्ति सिन्धवः मात्वेर्नः सन्तवोषधीः मधुनक्तमुतोषसि मधुनक्पार्थिवगुम्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्या मात्वेर्गावो भवन्तु नः ओम स्वादुष्पवस्य दिव्याय जन्मने स्वादुरिन्द्राय सवेतु नाम्ने स्वादुरमित्राय वरुणाय वाजवे बृहस्पतये मधुमागमदाभ्यः क्षीरं दधिकृतं चैव मधुशर्करयायुधम् पञ्चामृतं ग्रहाणेन जगन्नाथ नमोऽस्तु ते पञ्चामृतस्नानं समर्पयामि षष्ठेन शुद्धोदकस्नानम् ॐ तद्वारान्धुराधर्षा नित्यपुष्टाङ्करीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम् ओम आयने ते परायणे दूर्वारोहन्त पुष्पिणे तदाश्च पुण्डरीकाक्ष समुद्रस्य ग्रहा इमे गन्धोदक पुष्पोदक स्नानं समर्पयामि शुद्धोदक स्नानं समर्पयामि शुद्धमुखे आचमनीयं समर्पयामि गन्धाक्षतपुष्पं समर्पयामि नमस्करोमि उत्तरे निर्माल्यं विस्रस्य अभिषेकं कुर्यात् हरिः ओम। अभी रुद्र हम बोलते हैं, आप सब लोग एक एक आके महाराज की मूर्ति के ऊपर पानी डाल के अपने अपने जगह पर बैठिए सब। हाँ, जल्दी जल्दी आइए। ओम इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्ता मदानि सगुंसि सद्विश्वे देवास्सोक्तवाचः पृथिवीमातरमामाहि गुंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यो वाचमुद्यासगुसुश्रोषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभाये पितरो न वदन्तो ओम शान्तिः शान्तिः शान्तिः। ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रभञ्जव उतो ऋषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत नमः शिवं बभूवते धनुः शिवाशरव्याया तव तया नो रुद्रमृडया याते रुद्रशिवा तनुरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्दाभिजागशीः या विशङ्गिरिशन्तास्ते विपर्षस्तवे शिवाङ्गिरित्रता घोरमाहिगोसे पुरुषं जगत शिवेन च सा त्वा गिरिशाच्छावदांसि यथा न सर्वमिज्जगद यक्ष्मगुं सुमन असत अच्छवोचदधिभक्ता प्रथमो दैव्योऽभिषक अहेगोष्ठ सर्वान् जम्भयन् सर्वाश्चयात धान्यः असव्यस्ताम्रो अरुण तपभ्रस्व मंगलः ये चेमागुं रुद्राभितो दिक्षश्रिता सहस्रशो वैशाखुं हेड ईमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उदैनं गोप अदृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे सत्त्वानो हन्तेभ्यो करं नमः प्रमुञ्च धन्वनस्तु वयोरात्नियोज्याम् याष्टते हस्तैषवः पराता भगवोप अवदत्य धनुस्तुगं सहस्राक्षिषते शुते निशीर्षल्यानामुखा शिवो नः सुमनाभव विज्जन्धनः कपर्दिनो विशल्यो बाणवागुं उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतर्मेरुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय दृष्टवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथो यशिस्तवारे अस्मन्निधेहितम् श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषेमते पथीनां पतये नमो नमो बभ्रुषाय विव्याजनेन्द्राणां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो
नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय तथा विनय क्षेत्राणां पतये नमो नमः सूदाय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे माणिकाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो क्षैर्घोजाय क्रन्दय देवतीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वानां पतये नमः नमः सहमानाय निर्व्याजनाभ्याजनीनां पतये नमो नमः ककुभाय निषङ्गणे स्तेनानां पतये नमो नमो निषङ्गणे श्रुतिपदे तस्कराणां पतये नमो नमो वच्चते स्ताजोनां प्रलाक्षितते च प्रक्षितते च नमो वक्किरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिहतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां माभेर्मा रोमो येषां कञ्चनाममत याते रुद्रशिवा तनो शिवा विश्वाहभेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमा गुरुरुद्राय तवसे कवर्दिने क्षयद्वीराय प्रवरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन् जनातुरम् मृडानो रुद्रोतरो वयस्कृते क्षयद्वीराय नमसा विधेमते वाच्छञ्जयोश्च मनुरायजे पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तपदमानो अर्भगम् मानो क्षन्तपदमानो क्षजम् मानो वधे पितरम् मोदपातरम् म्रियामानस्तनवो रुद्रवीरिषः मानस्तोकेतनगे मान आयुषमानो गोषमानो अश्वेशरीरिषः वीरान्मानो रुद्रभावितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पौरुषज्ञे क्षयद्वीराय सुम्नमस्मेते अस्तो रक्षाचनो अजितदेव बृहस्पतिः शर्म यच्छद्विपरः स्वरे श्रुतं गप्तसदैवानं व्रजन्न भीममहात्ममुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निरबन्धु सेनाः परिणो रुद्रस्य हेतुर्मृडक्तपरिद्वेषस्य दुर्मतिरघायोः अवस्थिरा मगवद्धस्तनुष्वमेकस्तोकाय तनयाय मृडय मेघष्टवशिवतपशिवो नः सुमना भव परमे रक्षाय धन्यधाय कृत्यं वसान आचर पिनाकं विभ्राजहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयो निमस्मन्निरबन्धुदाः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याः वेदागुं सहस्रयोजने वधन्वानि तन्वसे अस्मिन् महत्कर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्रितकण्ठाः सर्वा अथाक्षमाचराः नीलग्रीवाश्रितकण्ठादिमगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्तमर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु विपतो जनान् ये कथाम्पतिरक्षगल्यनप्रदायभ्युदः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे येषागुं सहस्रयोजने वधन्वानि तन्वसि नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिवि येषामन्नं गातो वर्षमिषमस्तेभ्यो दश प्राचीर्दश दक्षिणान् दश प्रदीचैर्दशोदीचैर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यञ्जश्वायश्च नोद्वे कृतं भोजं वे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् सञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्कश्च मे भगश्च मे द्रविणञ्च मे गन्धा च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे सम्पृच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीरञ्च मे लयश्च मरतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे देवादश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे शयनञ्च मे शोषा च मे सुदिनञ्च मे एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे
विगुंसतिश्च मे चतुर्विगुंसतिश्च मेष्टाविगुंसतिश्च मे द्वात्रिगुंसश्च मे षट्त्रिगुंसश्च मे चत्वारिगुंसश्च मे चतुश्चत्वारिगुंसश्च मेष्टाचत्वारिगुंसश्च मे वाजश्च प्रसवश्च पिजश्च कृतश्च सुवश्च मोक्षा च वृष्टिश्चान्त्यादिनश्चान्तिश्च भुवनश्च भुवनश्चाधिपतिश्च ॐ इडा देवहोर्मधुर्यग्निर्बृहस्पतिरुक्थामदानि सगुंसि सद्विश्वे देवास्सोत्तवाच पृथिवीमा धर्मा माहिगुंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमदे देवे भावाचमुद्यासगुंसश्रोतेण्या मनुष्ये हस्तं देवा अवन्तु शोभायै पितरो न मदन्तु ॐ शान्तिः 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 ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाच्चवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय सर्वकामप्रदाय ॐ भवबन्धविमोचनाय आम् असाध्यसाधनाय ह्रीं सर्वविभूतिदाय ह्रौं असाध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनः क्षोभणाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय ग्रां चिरञ्जीविने वषट्वशीकुरो वशीकुरो वौषट् आकर्षय आकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ख ख स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्दि छिन्दि ग्रह निवारय निवारय व्याधि विनाशय विनाशय दुःखं हर हर दारिद्र्यं वित्रावय वित्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नो दत्तः प्रचोदयात् ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्यजेन सविता रथेन देवो याति भवना विपश्यन् ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्ण्यम् वाजस्य सङ्गथे अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् वागं रेतागं सजन्वते ॐ उद्बुद्धस्वाग्ने प्रतिजाग्रह्येन मिष्टा ऊर्ध्वे सकृजेथा वयं च उदग्रन्वग्गस्वापितरय्यवानमन्नादागं सेत्वैतन्तुमेतम् ॐ बृहस्पते अतियधर्यो अर्हाद्युमद्विभाति कृतमज्जनेषु यद्वेद यच्छवसर्त प्रजातत तस्मासद्रविणन्धेः चत्रम् ॐ द्रवः शुक्राय भानवे भरद्वम् हव्यं मतिञ्चाग्नये सुपूतम् यो देव्यानि मानुषा जनोगुंसे अन्तर्विश्वानि विद्मना जगाति ॐ शन्नो देवीरविष्टय आपो भवन्तु भीतये संयोरभिस्रवन्तु नः ॐ तयानश्चित्र आवुवदूति सदा वृधः सखा तया चतुष्टया व्रता ॐ चेतं प्रक्मन्न चेतवे पेशो पर्या अभेषसे समुषद्भ्रजा यथा शीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभोमिं विश्वतो अत्यतिष्ठद्दशाङ्गुलम् यद्भूतं यच्च भव्यम् यदन्येनाधिरोहते तावानस्य महिमा अतोऽज्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादूर्ध्व
यद्भूतैः पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत शासनानशने अभि तस्माद् विराड जायत विराजो अधिपुरुषः जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्मः शरद्धविः सप्तास्यासन् परिदयः सप्त समिधः कृताः देवा यद्यज्ञन्तन्वाना अवत्थन् पुरुषं पशुं यज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयुगन्त साध्यारसजश्च तस्मात् सर्वहुतः सम्भृतं वृषराज्यम् पशो गुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् सर्वहुतः यतः सामानि जज्ञरे दागुंसि जज्ञिरे तस्मात् यतस्तस्मादजायत तस्माद्विश्वा अजायन्त ये केचोभयादतः गावोह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यदतुः कलिधाव्यकल्पयन् मुखक्यमस्य गो बाहो कापूरोपादा उच्यते ब्रह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य द्वैष्यः तद्भागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत तथा भूमिदिशः श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तपसस्तु पारे सर्वाणि रूपाणि विचित्रधीरः नावानि कृत्वा भवतन यदास्ते माता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशश्चतस्रः त्वमेव विद्वान् अमृत इह भवति नान्यः पन्था अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः स्मरणमात्र सन्तुष्टाय महाज्ञानप्रदाय महायोगिने अवधूताय अत्रिपुत्राय ओम भवबन्ध विमोचनाय ह्रीं सर्वविभूतिदाय अयं वाक्प्रदाय सौः सर्वमनः क्षोभनाय गौं भूमण्डलाधिपत्यप्रदाय औषधाकर्षयाकर्षय फट् उच्चाटय वर्णस्य हिरण्यस्य जन्मवेद सुवर्ण आत्मना भवति ओम भूर्भुवस्वः सद्गुरुदत्तात्रेयाय देवताभ्यो नमः आवरणार्थे अक्षतान् समर्पयामि दत्तात्रेयाय देवताभ्यो नमः विलेपनार्थे गन्धं समर्पयामि गन्धोपरि अलङ्करणार्थे अक्षतां समर्पयामि माल्यादीनि सुगन्धीनि मालत्यादि ओम गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः ओम वासुदेवाय नमः प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः पुरुषोत्तमाय नमः ओम अधोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः उपेन्द्राय नमः ओम हरये नमः ओम रामाय नमः ओम रामाय नमः ओम कृष्णाय नमः ओम बौद्धाय नमः ओम कल्किने नमः ओम दशावताराय सांगाय सपरिवारेभ्यो नमो नमः ओम भूर्भुवस्वः सद्गुरुदत्तात्रेयाय देवताभ्यो नमः नाम पूजार्थे भवनाना विध परिमळ पत्र पुष्पाणि समर्पयामि ಇದು ಥಾಲಿ ಸೌಟ್ ಒಂದು ಬೇಕು ಆ ಥಾಲಿ ಸೌಂಡ್ ಒಂದು ಕೊಡು ಥೋರಸ್ ಅಷ್ಟೇವಲ್ಲ ಥೋರಸ್ ನೀವೆದಕ್ಕಿಂತ ತೋರಿಸ್ತೀವಿ ಪಂಚಾಮೃತ ಹಣ್ಣು ಒಂದು ಸ್ವೀಟ್ ಹಾಂ ಅದ ಒಟ್ಟು 3 ತಟ್ಟಿ ಒಂದು वो थोड़ा पानी डाल के वो बाद में होमम होने के बाद कर्पूर कड्डी ಇಲ್ಲಿ ದೀಪ ಅದು ಅದೇ ಅಲ್ಲೇ ಇಲ್ಲ ರೆಡಿ
तो पक्षात फेस बताओ लगना ओम त्र्यंबकं यजामह इत्याह वै तदाह उत्किरन्ते भगस्य लेप्सन्ते मोते कृत्वा सयन्ते यथा जनय्यते वसङ्करोति तादृगेव तत् एष ते रुद्रभाग इत्याह निर्वत्ते अप्रते क्षमायन्ते अपः परिषिञ्चे गुरु दत्तात्रेय देवाच देवताभ्यो नमः मंगलारतिकरीपं समर्पयामि दीपानंद ओम भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् प्रार्थनम्